Om Sri Gurubhyo Namaha Hari Om Maha Om Sita Janita Janitayaha Chavyaha Chavyayaha Imanum Satya Dharma Satya Dharma Jajana Satya Dharma Eti Satya Dharma Jajana Eti Jajana Pascha Chapaha Paschandra Chandra Brahati Jajana Jajana Kasmai Kasmai Devaya Devaya Havisha Havisha Vithema Vithema Eti Vithema Abhyavartasva Prithivi Abhyavartasvetya Bhi Avartasva Prithivi Yajnena Yajnena Payasa Payasa Saha Saheti Saha Mante Shri Vishwa,
परुषः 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 परु
ప్రతిమామితి విశ్వరూపం పరిబ్రహ్మే హరసా
Krama सिंधोभ्यः गिरिभ्यः गिरिभ्यः गिरिभ्यः
प्रेति महीत्वाग्नि इन्द्राग्नि विश्वा इति इन्द्राग्नि विश्वा भवनादि कन्यास्यक्षये पाथ दिवः महसः इति वि महसः पातमः पातमोजनः पातमैति सुगोपातमः इति जनः यज्ञवाहसः इति यज्ञवाहसः मदीना शृणुताहवम् हवमिति हवम् श्रियसे काम् भानुभिः भानुभिरिति भानुभिः क्षिरे रश्मिभिः रश्मिभिरिति रश्मिभिः त्रिक्वभिः सुखादयः त्रिक्वाभिः सुखादय इति सौखादयः वाशीमन्तः श्रीमन्त इष्मिनः वाशीमन्त इति वाशीमन्तः भीरवः भीरवो विद्रे प्रियस्य मारुतस्य मारुतस्य धाम्नः इति धाम्नः वते हेडः उते उत्तमम् तम विद्युते तमयानः शुक्रः आभवते सदावृधः सदावृधः सखाया वृताः भाविनः हृणायोनिति दोहो हृणायो हृत्स्वसः नित्यासन् इषो हृत्स्वसमयो भोरे हृत्सो असहायः मयः भोरे येषाम् भृत्याम् ऋणधते यत्सः जीवादि जीवादेवानांशः भवन्तो वाजे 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 वाजैति वाजे वाजे अप्सग्नेऽप्सेत्यपसः औषधि औषधिरणारुध्यसे रुध्यसे सञ्जायसे जायसे पुनः पुनः सोमाद्युमाणि विद्योमाणि देवाशव्रतः वृषाव्रतः धर्माणि धर्माणि दधिषे दधिषे ब्रह्मे वरुणते त्वान्नः अग्ने सह त्वान्नः अग्ने इत्यग्ने ॐ अपान्त्वा मन्ये साधयाम्यपान्त्वान् साधयाम्यपान्त्वान् ज्योतिषी सदस्थे साधयामि सदस्थैति सदस्थे साधयाम्यपान्त्वा साधयाम्यपान्त्वा योनौ साधयामि साधयाम्यपान्त्वा साधयामि गायत्री छन्दः छन्दः जगति छन्दः निष्टुपे छन्दः निष्टुपे पङ्क्तिः छन्दः छन्दः पुरः प्राणः भव्वायनः प्राणः भव्वायनोपसन्तः प्राणायनः गायत्री वासन्ति गायत्र्यं गायत्रापुंशोपाकुंशोपाकुंशोत्रिवृतेवृतेवृतरसन्तरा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 सन्त
ప్రజాపతి గృహీతయా ప్రాణాం గృహ్ణామి ప్రజాభ్యః విశ్వకర్మ విశ్వకర్మ తస్య విశ్వకర్మ విశ్వకర్మణః శకర్మణ గ్రీష్మః శకర్మణ విదివై విశ్వకర్మణ విశ్వవానసః కృష్ణుకృష్ణం ద్రైష్మీ ద్రిష్టుభః అయినా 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 అయినా
यावयत्यन्तः यावः यावात् पञ्चदशः यावादित्यन्तः यावात् पञ्चदशः पञ्चदशादिति पञ्चदशः बृहत् पञ्चदशादिति पञ्चदशः भरतः मित्रावरुणो देवता मित्रावरुणाविति मित्रा
varuna devata pushtam chandra vina meka vigumsha stavah meka vigumsha masah utrinava vartane utrinava vartane sturyava utrinava vartane yavadvayah yavadvayah durjavayah skandah skandoyana skandaritya skandah taradvatah taradvato vatah vatayityuttarat vatah pratnah ऋषि ऊर्ध्वा दिशा दिशां हेमंत शिशिरौ शिशिराविधि हेमंत शिशिरौ बृहस्पति त्रिपुंशवर्तने पृष्ठवाने हृदित्रयस्त्रिपुंशावर्तनेष्ठवाद्वयः पृष्ठावायाणा विश्वग्वातः सुवर्णः पितरः पितामहः नाथैर्वयः नाथैर्वयः त्वा ईश्वर नारायणः
Yashvina Adharyo Adharyo Sadayata Adharyo Ityadharyo Sadayata Miha Yatva Vedipta Vangme Anavidiprahanam Evahe Vahyapana Vanamme Anavidyavanam Evahe Vahyapana Vanamme Anavidivianam Evahe Vahyachakshah Vahyacharme Vahyavihaha Shrotram Shrotakayapaha Pinvasadhi Oshadirjinva Shri Vishwa
छन्दः पंक्तिः छन्दः उष्णिः उष्णिः छन्दः बृहति बृहति छन्दः ऋष्टुपदश्च छन्दः छन्दः विराय छन्दः विराणि विराय गायत्री छन्दः ऋष्टुपदश्च छन्दः जगति छन्दः पृथिवी छन्दः अन्तरिक्षं छन्दः द्यौ छन्दः समाः छन्दः नक्षत्राणि छन्दः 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 कृषि छन्दः हिरण्यं छन्दः गौरो छन्दः छन्दः स्वः छन्दः छन्दः देवता देवता सूर्यः देवता चन्द्रमा देवता वसवः देवता रुद्रा देवता आदित्या देवता विश्वे देवा देवता मरुतः देवता बृहस्पतिः देवता इन्द्रः देवता वरुणः देवता मूर्धा ध्रुवासि धरुणा समीचीर्दिशः स्तोमः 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 स्तोमः
ौच्छदन्तः औच्छदन्तरस्याञ्च रथि प्रविष्टा
ಸ್ವರೂಪೇತಿ ವಿಶ್ವ
rupa bali ragni ke toh rityagni ke toh samanthanga samasyamana samasyamana vibhrati samasyamaneti so apasyamana jara rama jare agarushaha vityagaha nam patni patri prathama sameyam agadha netri janitri prajana namiti prajana sati bahutha dosha bhuteti bahutha dakshasi satyajirna natta sanjarayasi sarvam sarvam anyate anyate jata jatan pranuda satna samanna prati jata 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 veda veda nudasva veda iti jata veda asmeti nudasva asmeti dihi asmeti sumana hedan sumana iti sumana
Jumaduta Jumadarevate Dihididihi Dhinaha Akne Chivyaha Vishwayurthehi Vishwayurthi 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 Yantam
Patha, Marutaru, the Manarbanam, Narbanam, Rathe, Shubham, Kanva, Abhipra, Yatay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 at
विश्वकर्मण्येति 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 विश्वकर